श्री चतुर्थामूर्तये नमः। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंश ऋषिभ्यो नमो गुरुभ्यः। सर्वोपलब्धवरहित प्रज्ञानघन प्रत्यकर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम ईशावास्य विदग्गुं सर्वं यक्तिं च जगत्यां जगत् तेनात्यक्ते कुर्वन्नेवेह कर्म असूर्यान् जनान् अनेजदेकं जमीयो नैनद्देव आप्नुवुर्पूर्ववर्षत्। तत्र सर्वादौ सम्मानिताः अतिथयः सन्ति आचार्य रामकुमार शर्मा महोदयः। एते सुदूरात् राजस्थान जयपुरतः समागताः सन्ति। इदानीं कुलपतयः निदेशकाः तेषां सम्माननं कुर्वन्ति। ततः परम् अस्मदीयाः एव पूर्वतन विभागाध्यक्षाः ये परमस्ति अध्यक्षीय भाषणम् एतदर्थं परिसरस्य निदेशकवर्याः प्रार्थ्यन्ते ते अत्र आगत्य अध्यक्षीय भाषणेन सर्वान् उपकुर्वन्तु इति। मंचस्थान् विदुषः नमस्करोमि। सभागारे च उपस्थितान् सर्वान् आचार्यान् विदुषः प्रणमामि तथा प्रतिभागिनः छात्रान् अभिनन्दामि। यथा भवन्तः जानन्ति अयम् एकः महान् अवसरः अस्माकं कृते प्रमोदस्य यद् अद्य आरभ्य 7 दिवसान् यावत् अस्माकं परिसरे एका कार्यशाला इदानीम् अनुष्ठीयते। सा च कार्यशाला हैमन्त्या कार्यशाला। हैमन्त्या कार्यशाला इत्युक्ते प्रायः शीतकाले हेमन्तकाले इयं कार्यशाला प्रवर्तते। विंटर कोर्स यथा भवति आङ्ग्लभाषायां विंटर कोर्स समर कोर्स भवति तथैव विंटर कोर्स भवति। कुलपति महोदयानाम् अयम् अभिनवः प्रकल्पः। यथा समर कोर्स भवति ग्रीष्मकालिकी कार्यशाला भवति तथैव अस्माकं परिसरेषु यदा शीतावकाशः भवति तदानीं कश्चन कार्यक्रमः भवेत् हैमन्त्यः कार्यक्रमः। तादृशी एव कल्पना आचार्याणां कुलपति महोदयानां श्रीनिवास बर्खेडी महोदयानां वर्तते। तदनुसारं यथा इदानीं रामकुमार शर्मा महोदयैः उक्तं यत् प्रतिपरिसरं काचन कार्यशाला इदानीम् आयोज्यते। कुत्रचित् काव्यम् आश्रित्य कुत्रचित् नाटकम् आश्रित्य कुत्रचित् च गद्यम् आश्रित्य अस्माकं परिसरस्य कृते यः विषयः प्रदत्तः सः विषयः आसीत् गद्यभागः। यस्मिन् दिने
मुख्यालयात् पत्रम् आगतं यत् एका कार्यशाला हैमन्त्या कार्यशाला श्री सदाशिव परिसरे भवेत्। तस्य विषयः अस्ति गद्यभागः। तदानीमेव संयोगः आसीत्। आचार्य किशोर कुमार दलाई महोदयाः अत्र माम् आगत्य उक्तवन्तः यत् वयं साहित्य विभागे काञ्चित् कार्यशालाम् आयोजयितुम् इच्छामः। कमपि प्रस्तावं भवन्तः अग्रे सारयन्ति चेत् वयं प्रेषयितुम् इच्छामः। मया उक्तं कस्मिंश्चित् समीचीनसमये एव भवान् आगतो अस्ति। इदानीमेव मया एकं पत्रं प्राप्तं कुलपति महोदयानां निर्देशानुसारं यत् अस्माकं परिसरे एषा कार्यशाला आयोजनीया। अतः आदौ एतामेव कार्यशालाम् आयोजयतु, अनन्तरं पश्यामः भवतां यः प्रस्तावः वर्तते। ते अङ्गीकृतवन्तः। साहित्य विभागः कार्यशालाम् इमाम् आयोजयितुम् अङ्गीकृतवान्। तदनन्तरं यथा कल्पना अस्माकम् आसीत् कश्चन विलम्बः जातः। हेमन्तकालः प्रायः गच्छति इदानीं, तथापि शीतं पूर्णरूपेण न गतं। शीतावकाशः गतः, शीतं न गतम्। अतः हैमन्त्या कार्यशाला सार्थकी भवति अस्माकं परिसरे अपि। अस्यां कार्यशालायां के व्याख्यातारः भवेयुः इति किञ्चित् चिन्तनं तदनन्तरं जातं। दलाई महोदयैः सुशान्त राज महोदयैः उक्तं त्रयो वा चत्वारः वा विद्वांसः व्याख्यातारः आयास्यन्ति, तत्र पाठयिष्यन्ति। अन्यत्र परिसरेषु तथा भवत्यपि कुत्रचित् त्रयः व्याख्यातारः, कुत्रचित् चत्वारः व्याख्यातारः पाठयन्ति। मया चिन्तितं व्याख्यातारः बहवः भवन्ति चेत् तेषां शैल्यः अपि भिन्नाः भवन्ति। अद्य एकां शैलीम् आश्रित्य छात्राः पठन्ति, अपरस्मिन् व्याख्याने अन्यस्य शैलीम् आश्रित्य, परस्मिन् दिने अन्यस्य शैलीम् आश्रित्य, तर्हि काचित् बाधा भवति। सर्वेषां शैली व्याख्यातारः विद्वांसः तु पाठयन्ति, सर्वेषां ज्ञानमस्ति, सर्वे पठन्ति, परन्तु शैली भिन्ना भवति। तेन कदाचित् काठिन्यं भवेत्। अतः द्वौ एव व्याख्यातारौ स्तः। एकः व्याख्याता सम्पूर्णे दिने पाठयितुं न शक्नोति, व्याख्यानद्वयम् अधिकाधिकं कर्तुं प्रभवति। अतः द्वौ व्याख्यातारौ भवतः चेत् 4 व्याख्यानानि एकस्मिन् दिने भवन्ति। अतः छात्राणाम् अवबोधने क्लेशः न भवेत्। अतएव 2 एव व्याख्यातारौ विद्वांसौ चेतव्यौ। तो सहसा अस्माकं मनसि 2 एव विद्वांसौ आगतौ। तेषां परिचयस्य आवश्यकता नास्ति। स्वागतभाषणे सुशान्त महोदयैः तेषां परिचयः प्रदत्तः। ते तु स्वयमेव सुनामधन्याः वर्तन्ते। आचार्याः सूर्यमणि रथमहोदयाः, अत्रत्याः छात्राः, अध्यापकाः, आचार्याः सर्वे तान् जानन्ति, तेषां वैदुष्यं जानन्ति। नैकेषु अवसरेषु ते अत्र आगत्य छात्रान् उद्बोधितवन्तः अपि। आचार्य रामकुमार शर्मा महोदयाः प्रसिद्धाः साहित्यिकाः, कवयः, महाकवयः। एते केन्द्रीय संस्कृत विश्वविद्यालयस्य प्राक्तनः अधिष्ठातारः, साहित्य विद्यास्थानस्य साहित्य विद्या शाखायाः जयपुर परिसरस्य अध्यक्षचराः, आचार्यचराः। एतेषाम् आगमनेन वयं वस्तुतः धन्यः। आचार्य सूर्यमणि रथमहोदयानां पुनरागमनेन वयं धन्याः। अस्माकं छात्राः भवतां वैदुष्यैः उपकृताः भविष्यन्ति इति अस्माकं महत् सौभाग्यम्। बाणः
महान कवि महाकवि पद्यम् आश्रित्य नैके महाकाव्याः कालिदासादयः अभवन् गद्यम् आश्रित्य महाकवयः विरलाः भवन्ति कदाचित् बाणभट्टस्य कादम्बरीं मनसि कृत्य विद्वद्भिः उक्तं गद्यं कवीनां निकषं वदन्ति यादृशं प्रौढत्वं कादम्बर्याः गद्ये वर्तते गद्यभागे वर्तते गद्यांशे वर्तते तस्य वैशिष्ट्यं किमिति अस्माकं पूर्ववक्तृभिः प्रतिपादितं गद्यसाहित्यस्य विकासक्रमः आचार्य रथमहोदयैः प्रतिपादितः बाणस्य कादम्बर्याः किं वैशिष्ट्यमिति आचार्य रथमहोदयेन आचार्य रामकुमार शर्मा महोदयेन प्रतिपादितमेव मया न किमपि अधिकं वक्तव्यं बाणभट्टस्य कादम्बर्यां न कश्चन तादृशः विषयः वर्तते संसारे जगति यः विषयः बाणभट्टस्य कादम्बर्यां नायाति यस्य वर्णनं बाणभट्टस्य कादम्बर्यां नायाति नगर पर्वत नदी नद आश्रम सर्वेषां प्राकृतिक तथा नागरीय ग्रामीण सभ्यतानां तत्र वर्णनं लब्धुं शक्यते आचार्यैः सर्वम् उक्तं मया पृष्ठपेषणं न कर्तव्यं समयोपि तथा अस्माकं पार्श्वे न वर्तते अतएव बाणोच्छिष्टं जगत्सर्वम् इति सूक्तिः प्रसिद्ध्यति एतेषां विषये बाणभट्टस्य विषये नैकाः सूक्तयः प्रसिद्ध्यन्ते बाणी बाणो बभूव इति इदानीं शर्ममहोदयैः उक्तं स्वयं बाणी बाण बभूव कदाचित् वाल्मीकिविषयेपि तस्मिन्नेव श्लोके वर्तते श्लोकः इदानीं न स्मर्यते या बाणी बाणो बभूव कबीरदण्डी न संशयः प्रायशः अस्मिन् श्लोके भवेत् तद्दण्डिः अनन्तरं पृष्टवान् यदि बाणः बाणी बभूव तर्हि अहं किम् तदा सरस्वत्या उक्तं कबीरदण्डी न संशयः एवं यथा अहं स्मरामि पूर्णरूपेण न स्मरामि यद्वा भवतु बाणभट्टः एतादृशः कविः वर्तते येषां सप्तमशताब्दीयः कविः यते तथा आचार्यमहोदयैः उक्तं ततः पूर्वम् अपि नैके गद्यकाराः आसन् विरलाः आसन् किन्तु नैके आसन् यथा सुगन्धोः वासवदत्ता विषये इदानीं चर्चा जाता दण्डिनः दशकुमारचरितमपि प्रसिद्ध्यते अन्यानि गद्यकाव्यानि सन्ति परन्तु कादम्बर्याः यद् वैशिष्ट्यं तत्तु संस्कृतज्ञैः छात्रैः अध्यापकैः सर्वैः ज्ञायते एव एकं प्रसङ्गं केवलम् उद्धर्तुम् उच्चये यद् अयं जनः यः भवता संवादं करोति सः उत्तरप्रदेश संस्कृत संस्थानेन बाणभट्ट पुरस्कारेण पुरस्कृतः तदर्थं वदामि बाणभट्टस्य यादृशी किं यादृशं महत्त्वं वर्तते तादृशं महत्त्वं आधुनिककविषु 1% भवति चेत् तद् गौरवाय भवति इदानीं ते गद्यकाव्यं लिखन्ति मया नैके कथासङ्ग्रहाः विरचिताः नैके उपन्यासाः अपि लिखिताः कथाः प्रायः लिखामि नीरवशोनः इति मदीयः यः कथासङ्ग्रहः प्रथमः कथासङ्ग्रहः आसीत् तं कथासङ्ग्रहम्
बाणभट्ट पुरस्कारेण पुरस्कृतः येन केन प्रकारेण बाणभट्टस्य नाम्ना अस्माकं योजितं भवति चेत् अस्माकं तु महत् पुण्यं कदाचित् स्यात्। तादृशः कश्चन गौरवः अस्माभिः लभ्यते। अस्तु, प्रसङ्गः आगतः, बाणभट्ट पुरस्कारेण पुरस्कृतः। अद्य बाणभट्टस्य कादम्बरीम् अधिकृत्य कार्यशाला प्रवर्तते। अतः प्रसङ्गं स्मारयितुं भवन्तः कदाचित् जानीयुः, स्मारयितुं कश्चन उत्साहः आगतः, अतएव उक्तवान्। यथा इदानीं सुशान्तमहोदयैः अथवा दलाई महोदयैः केनचित् उक्तं, प्रायः यत्किञ्चित् वक्तव्यं भवति अस्माकं वस्तुतः किं भवति, यः अध्यक्षः भवति तस्य समीपे अधिकः समयः न भवति, प्रायः विलम्बायितः समयः दृश्यते अध्यक्षीयभाषणसमये। अत एव प्रायः मया किं क्रियते, किञ्चित् प्रसङ्गम् अधिकृत्य किञ्चित् अनुष्टुप् छन्दसा लिख्यते, तदेव श्रावयामि चेत् स्वल्पेन एव कालेन मम वक्तव्यम् उपसंहर्तुम् इच्छामि। अत एव मया इदानीमपि किञ्चित् इमं प्रसङ्गम् अधिकृत्य लिखितं। कानिचित् पद्यानि न सन्ति, अस्माकं सामर्थ्यं नास्ति। यदि एतत् पद्यं भवति तर्हि यथा शर्ममहोदयैः इदानीम् उक्तम्, इतः किञ्चित् ततः किञ्चित् गृहीत्वा यदि लिखामः तर्हि कविचौरः भवति इति यथा भवति तथैव। तत्तु मदीयं किञ्चित् चिन्तनं नास्ति। बाणभट्टस्य विषये या स्थितिः वर्तते तामेव स्थितिं किञ्चित् अनुष्टुप् छन्दसा यदा निरूप्यते तत्र कवित्वं न भवति, केवलम् आत्मसन्तोषाय। केवलं सारं वदामि। प्रसिद्धं गद्यकाव्यं वै कादम्बरीः संस्कृते यत्काव्यं बाणभट्टस्य रचनासु विशिष्यते। नैकाः अन्याः रचनाः भवन्ति एतेषां महाकविनाम्। उपन्यासविधास्वस्य गणनं क्रियते बुधैः, प्रथमोऽयम् उपन्यासः संस्कृते परिगण्यते। वैशिष्ट्यम् अस्य काव्यस्य सर्वथा प्रतिपादितं हन्त काठिन्यदोषेण काव्यं दुष्टं क्वचित् मतं। प्रारम्भिकश्च भागोस्य बाणभट्टेन कीर्तितं, शिष्ट एवास्य भागस्तु तस्य पुत्रेण पूरितः। शिष्ट एवास्य भागस्तु तस्य पुत्रेण पूरितः, तस्य पुत्रेण भूषणभट्टेन अवशिष्टः भागः पूरितः इति तथा पूर्ववक्तृभिः उक्तम्। चम्पूकाव्यस्य शैल्या च काव्यमेतत् विनिर्मितं गद्यमस्ति विशिष्यात्र, क्वचित् पद्यं विमिश्रितम्। पुनर्जन्म रहस्येन प्रेम मानवीयं क्वचित्, वर्णनं जन्मत्रयस्य जुगपद् अत्र दृश्यते। एकस्मिन्नेव काव्ये जन्मत्रयस्य वर्णनम् अत्र द्रष्टुं शक्यते। तथा यदा भवन्तः पठिष्यन्ति इदानीं कादम्बर्याः यः भागः निर्धारितः भवति भवन्तः ज्ञास्यन्ति। वर्णनं राजशोधानं मनोरमं न संशयः, एवं बहुविधं चित्रम् अस्याः विषयवस्तुषु। विषयवैविध्यम् अत्र द्रष्टुं शक्यते। ऋषिगन्धर्वकन्यानां खगमृगकथाः क्वचित्, प्रेमत्यागौ च कथायां तत्त्वम् आध्यात्मिकं पुनः। भावना मानवीया च सौन्दर्येणात्र चित्रिता, वर्णनं प्रकृतेश्चात्र विन्ध्याटव्याः क्वचित् पुनः। विन्ध्याटव्याः वर्णनं वर्तते, आश्रमाणां वर्णनं वर्तते। शैली जत्राधुनिक्यस्ति, शैली रूढा अस्ति परन्तु आधुनिकी अस्ति इति अहं वक्तुमिच्छामि। शैली जत्राधुनिक्यस्ति प्रौढा भाषा च राजते, अतः संस्कृतभाषायाः सम्यक् ज्ञानम् अपेक्षते। अस्य अध्ययनार्थं
संस्कृतभाषायाः ज्ञानम् अपेक्षते। संस्कृतभाषां यदि न जानाति कश्चित् तर्हि कादम्बरीम् अध्येतुं न शक्नोति। कथाश्च जटिला जत्र बुद्धिविलाससाधिका कथा कल्पनया पूर्णा विस्तृता चास्ति सर्वथा। जत्र प्रमुख पात्रेषु चन्द्रापेणो विशिष्यते कादम्बरी महाश्वेता सुकनाश सुकस्तथा। सुदीर्घ वाक्यविन्यास दीर्घ समास कल्पना तेन गद्य सौंदर्यं च सर्वथा परिवर्तते। समृद्धं गद्य साहित्यं कृत्या नया च भारते। समृद्धं केवलं संस्कृत साहित्यं न, संपूर्णं भारतीयं साहित्यं, भारतीयं गद्य साहित्यं अनया कृत्या समृद्धं भवति। समृद्धं गद्य साहित्यं कृत्या नया च भारते गद्य काव्य विकासे अस्याः कादम्बर्याः गद्य काव्य विकासे स्याः योगदानं महन्मतम्। कादम्बर्याः रसास्वादः विदुषां मदवर्धकः। कादम्बरी मदिरा भवति इति सूर्यमणि रथमहोदयैः आदौ उक्तं। तो कादम्बर्याः रसास्वादः विदुषां मदवर्धकः। सर्वेष्वेव मदेष्वेव काव्यमदो विशिष्यते। काव्यमदेन मोदन्तां काव्यरसेन मोदन्तां काव्यरसपिपासवः भवतु कार्यशालेयं छात्राणाम् उपकारिका। एवं किञ्चित् मया अनुष्ठुप छन्दसा पृष्ठभूमिः एव तत्र संक्षेपरूपेण प्रस्तुतः। वस्तुतः इयं कार्यशाला अस्माकं छात्राणां कृते महती उपकारिका सिद्ध्यति। अत्र सन्देहः नास्ति। तत्र एतादृशो विद्वांसो अस्मासु विराजयते तत्तु निश्चप्रचमेव कार्यक्रमोऽयं सफलः भविष्यति। साहित्यविद्याशाखा अन्येपि आचार्याः अत्र सन्ति। नवीनकुमार प्रधान महोदयाः अन्ये च आचार्याः साहित्यविभागीयाः समेपि आचार्याः अत्र विराजन्ते। तेषां प्रयासेन इयं कार्यशाला प्रवर्तिष्यते। वस्तुतः यदा पोस्टर् निर्माणं भवति स्म अस्माकं दायि महोदयेन अत्र लिखितमासीत् साहित्यविद्याशाखाया इयं कार्यशाला इत्येवं साहित्यविद्याशाखाया केन्द्रीयसंस्कृतविश्वविद्यालयस्य साहित्यविद्याशाखायाः कार्यशाला। मया उक्तं साहित्यविद्याशाखायां मास्तु, विश्वविद्यालयस्य कार्यशाला। वस्तुतः परिसरस्यापि नास्ति। इयं कार्यशाला सम्पूर्ण विश्वविद्यालयस्य कार्यशाला। तदनन्तरं सदाशिवपरिसरः आगच्छति। साहित्यविभागेन इयं कार्यशाला आयोजनीया इति तत्र पत्रे अपि उल्लेखः नासीत्। अन्येपि आयोजयितुं शक्नुवन्ति, कर्तुमपि अर्हन्ति, करिष्यन्ति, करणीयमपि। किमर्थं मया उच्यते केवलं साहित्यविभागीयाः छात्राः अत्र प्रतिभागिनः भवन्तु इति मम विचारः नास्ति। मम विचारः अस्ति अन्यविभागीयाः छात्राः अपि अत्र भागं गृह्णन्तु। तेपि साहित्यस्य सौन्दर्यं, साहित्यस्य रसास्वादं कुर्वन्तु। तथा तेषां कृते अयमेकः अवसरः। अब जः भागः अस्माभिः कक्षासु पठ्यते सः भागः किमर्थं पठनीयः? यः भागः न पठ्यते सः भागः इदानीं कार्यशालासु पाठनीयः। कल्पनायाः पृष्ठे एतादृश्याः कार्यशालायाः कल्पनायाः पृष्ठे अपि एतदेव उद्देश्यं कदाचित् माननीय कुलपति महोदयानां स्यात्। छात्राः कक्षासु ये ग्रन्थाः पठन्तु न, किन्तु ग्रन्थस्य नैके भागाः, नैके च अन्ये ग्रन्थाः एव एतादृशाः भवन्ति ये कक्षासु अस्माभिः न पाठ्यन्ते। महत्त्वपूर्णाः ग्रन्थाः सन्ति। ते महत्त्वपूर्णाः ग्रन्थाः अत्र ग्रीष्मकालिक्यां कार्यशालायां, हैमन्त्यायां कार्यशालायां तेषां ग्रन्थानामपि अध्ययनं भवेत्। अतः ममापि इदानीम् अनुरोधः वर्तते, यदि अन्यविभागीयाः छात्राः अत्र प्रवेष्टुकामाः सन्ति तान् प्रवेशयन्तु, तानपि आमन्त्रयन्तु।
ते अपि आगत्य अत्र पठन्तु। महान् कालः गच्छति, अतः अधिकम् अनुक्त्वा एते महेश झा महोदयाः, राजा गणपति शुक्ल महोदयाः अस्मासु विराजन्ति, शक्तिप्रसाद द्विवेदिनः तत्र निर्माणं वर्तते। किं साहित्यविभागे स्नेहलता गणपतिश्च अन्यपि साहित्यविभागे आचार्याः सन्ति। सर्वान् एकेन वाक्येन अभिनन्द्य विरमामि मिश्रा। धन्यवादः। वस्तुतः तेषाम् अध्यापनम् अस्माभिः श्रवणीयं। वस्तुतः यदि एतेषां व्याख्यानम् इदानीं यत् जातं वस्तुतः भूमिकाभागः एतैः पाठितः इदानीं, साक्षात् ग्रन्थाध्ययनम् इदानीं प्रचलिष्यति अस्माभिः वसतः। यदि अस्मिन् सभागृहे यदि भवति कार्यक्रमः, कदाचित् अन्येपि कार्यक्रमः मध्ये आगच्छन्ति चेत् व्याघातः अपि भवेत्। तथा छात्राणां संवादः, आचार्यैः सह छात्राणाम् इंटराक्शन्, संवादः यथा सम्मेलनकक्षेषु भवति तथा अत्र भवितुं न शक्नोति। अत्र यथा वयं भाषामहे छात्राश्च शृण्वन्ति, कक्षायाः स्वरूपम् अत्र नायास्यति इति मदीयं मतम्। अतः यदि सम्भवति तर्हि ग्रन्थालयस्य उपरि भागे यत् यः कक्षाः वर्तते, कन्फरेन्स् कक्षा, तत्रापि भवतु, अथवा तस्य पार्श्वे यः कक्षाप्रकोष्ठः वर्तते तत्र यथा छात्राः उपविशन्ति, तत्र बेञ्च् भवति, ते तत्र किञ्चित् लेखितुं शक्नुवन्ति, आचार्यान् किञ्चित् प्रष्टुमपि शक्नुवन्ति। यदि अवबोधः न भवति अथवा कश्चन प्रश्नः भवति ते प्रष्टुम् अर्हन्ति, अत्र प्रष्टुं न शक्नुवन्ति। अत एव यदि इदानीं सिद्धता तत्र नास्ति, इदानीम् अत्र चालयन्तु मध्याह्नभोजनं यावत्, तदनन्तरं तत्र किञ्चित् दृष्ट्वा तत्र साधयन्तु, तत्र एव चालयन्तु। अस्तु, धन्यवादः। तत्र अध्यक्षभाषणेन वयं सर्वे धन्याः। सम्प्रति धन्यवाद ज्ञापनस्य अयम् अवसरः।